ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे भवामः। अस्य अपत्याधिकारप्रकरणस्य अस्माकं क्रमे त्रयस्त्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ अस्माभिः औक्षमनपत्ये इति सूत्रमादाय विचारः कृतः। तस्य प्रत्युदाहरणे अनपत्ये किम् औक्ष्णः इति प्रत्युदाहरणं तत्सम्बद्धं भवति। यद्यपि औक्षं पदम् इति तस्य उदाहरणं भवति, तत्तु अस्माभिः विगतपाठे साधितमेव। ततः परं सूत्रं पठितं शपूर्वहन् धृतराज्ञामणि इति। शपूर्वः यः हन् अन् तस्य इनादेश्च भस्य अतः लोपः भवति अणिपरतः, अतः औक्षणः इति रूपं सिद्ध्यति। ताक्षणः इत्यपि सिद्ध्यति। हन्धातोः अकारस्य लोपे सति भ्रौणघ्नः धृतराज्ञः अपत्यं धार्तराज्ञः इति इमानि उदाहरणानि क्रमशः अस्माभिः साधितानि। ततः सूत्रम् अस्माभिः पठितं क्षत्रात् खः इति। क्षत्रियः इति जातौ रूपं साधितं। तत्र जातिभिन्नार्थे तु क्षात्रिः इति रूपं भवति इति च अस्माभिः तत्र पठितं। तदनन्तरम् अस्माभिः सूत्रम् आरब्धं तत्र कुलात् खः इति। तत्र सूत्रस्य अर्थः अपि तावत् दृष्टः। यद् कुल इत्यस्मात् शब्दात् तत्र अपत्ये अर्थे ख इति प्रत्ययः भवति। किञ्च तत्र कुलीनः इत्यस्य रूपस्य सिद्धिः अपि अस्माभिः कृता। एतावान् विषयः अस्माभिः गतपाठे त्रयस्त्रिंशे पाठे पठितः। तदधुना वयं चतुस्त्रिंशस्य पाठस्य आरम्भं कुर्मः। अपत्याधिकारप्रकरणस्य चतुस्त्रिंशः पाठः अधुना आरब्धः भवति। तत्र व्याख्यायाः गतपाठस्य अन्ते पङ्क्तिः इत्थम् आसीत्। कुलात् खः अपत्ये इति शेषः कुलीन इति खस्य ईनादेशः इत्यत्र वयं स्मः। ततः अग्रे व्याख्यायाम् अवधानं कर्तव्यम् अस्ति। तत्र कश्चन विचारः उपस्थाप्यमानः अस्ति। कथयति ननु समासप्रत्ययविधौ प्रतिषेधः इति। किञ्चिदस्य विचारः अस्माभिः ह्यः अपि कृतः। अद्यापि ताम् अवतरणिकां संस्मृत्य वयम् अग्रे गच्छामः। किं कथयति समासप्रत्ययविधौ प्रतिषेधः इति तदन्तविधिनिषेधात्। एवं खलु प्रकृतिप्रत्ययविधिः अस्ति एव। कः प्रत्ययः अस्ति? ख इति प्रत्ययः केन सूत्रेण विधीयमानः वर्तते? कुलात् खः इत्यनेन सूत्रेण विधीयमानः वर्तते अयं प्रत्ययः। कथयति तदन्तविधिनिषेधात् आढ्यकुलीन इति कथम् इत्यतः नाम तस्य समाधानम् अग्रे वक्ष्यते। परन्तु तत्र पक्षः स्थापितः यद्भोः कुलीनः इति प्रयोगः सिद्ध्यति, सत्यम्, अङ्गीक्रियते। परन्तु आढ्यकुलीनः इति न खलु सिद्ध्येत्। कुतः? यतः तत्र
कुलशब्दात् ख प्रत्ययः भवतु, कुलान्तात् ख प्रत्ययः तु भवितुं नार्हति। यतः प्रत्ययविधौ कर्तव्ये तदन्तविधिः तत्र निषिध्यते। समासप्रत्ययविधौ तदन्तविधेः प्रतिषेधः तत्र उक्तः वर्तते। एवं खलु? तर्हि तत्र कथयति, इति तदन्तविधेः निषेधात् आढ्यकुलीन इति कथं? तर्हि आढ्यकुलीनः इति प्रयोगः कथं? यतः अत्र कुलशब्दः तदन्तः वर्तते, नाम आढ्यकुलशब्दस्य अन्ते कुलशब्दः वर्तते, अतः अस्मात् ख इति प्रत्ययः न स्यात् इति। अतः तदन्तादपि इति मूले पश्यन्तु। तदन्तादपि नाम अयं ख इति प्रत्ययः तदन्तात् अपि भवति इति। कुतः कथयति? उत्तरसूत्रे अपूर्वपदात् इति लिङ्गात् इति। उत्तरसूत्रं नाम इतः अग्रिमं यत् सूत्रं वर्तते, किम् अस्ति तद्? अपूर्वपदादन्यतरस्यां यड्ढकञौ इति। एवं खलु? नाम तत्र अपूर्वपदादन्यतरस्याम् इत्यनेन इति तत्र किमुच्यते? अविद्यमानं पूर्वपदं यस्य तत् अपूर्वपदम् इति। नाम अपूर्वपदात् कुलशब्दात् अन्यतरस्याम् अर्थात् विकल्पेन यत् इति प्रत्ययः ढकञ् इति च प्रत्ययः भवति इति तस्य सूत्रार्थः अस्माभिः अग्रे पठिष्यते। समीचीनम्। एवं तर्हि तथा यदि अस्ति तर्हि यदि तदन्तः कुलशब्दः न भवत्येव, एकं चिन्तयन्तु, अथवा तदन्तात् कुलशब्दात् नाम कुलान्तात् ख प्रत्ययः यदि न भवत्येव, तत्रापि प्रत्ययविधौ तदन्तविधेः निषेधः यदि उच्यते, तर्हि अग्रिमसूत्रे अपूर्वपदात् इति कुलशब्दस्य यद्विशेषणं प्रदत्तं वर्तते तद् व्यर्थं खलु? तत्र उक्तम् अविद्यमानं पूर्वपदं यस्य, नाम तेन ज्ञायते, तेन निषेधेन ज्ञायते यत् कुलशब्दः क्वचित् पूर्वपदोऽपि भवति, अर्थात् तदन्तोऽपि भवति, नाम क्वचित् तस्य तदन्तस्यापि ग्रहणं खप्रत्ययविधानाय स्वीक्रियते, ग्रहणं क्रियते इति। अतः एव आढ्यकुलशब्दादपि तदन्तादपि नाम कुलान्तादपि तत्र ख प्रत्ययः भवितुम् अर्हति। अग्रे विद्यमाने सूत्रे अपूर्वपदात् इति पदग्रहणसामर्थ्यात् प्रकृते समासप्रत्ययविधौ प्रतिषेधः इत्यस्य वार्तिकस्य प्रत्ययविध्यंशे निषेधस्य शैथिल्यं भवति, अर्थात् सः निषेधः कुलशब्दविषये न प्रवर्तते इति कश्चन विशिष्टः प्रयोगः अत्र उक्तः। व्याख्यातारं पश्यन्तु किं कथयति। आढ्यकुलीन इति आढ्यकुलशब्दात् कर्मधारयात् खः इति। अत्र आढ्यकुलशब्दात् कर्मधारयात् ख प्रत्ययः भवति इत्यर्थः। अग्रे कथयति कुले आढ्यत्वप्रतीतिरत्र फलम् इति। नाम कुलं यद्वर्तते तस्मिन् आढ्यत्वस्य प्रतीतिः फलं भवति। एवं खलु? आढ्यञ्चैतत् कुलञ्च आढ्यकुलं तस्य आढ्यकुलस्य अपत्यम् आढ्यकुलीनः। एवं रीत्या तत्र प्रयोगः ज्ञातव्यः। खस्थाने ईनादेशः, अन्यानि सर्वाणि कार्याणि तु भवन्तः जानन्ति एव, आदिवृद्ध्यादिकम् अलोपादिकञ्च।
अग्रे कथयति कुलीनशब्देन कर्मधारयेतु तत् अप्रतीतिरिति भेदः इति। नाम प्रकृते आढ्यशब्दस्य कुलशब्देन सह कर्मधारयः उच्यते, न तु आढ्यशब्दस्य कुलीन इत्यनेन शब्देन सह कर्मधारयः उच्यते। एवं खलु? नाम अत्र व्याख्याता किं कथयितुम् इच्छति तद् पश्यन्तु, तद् गृह्णन्तु तस्य हृदयं। नाम किमर्थं तदन्तात् तत्र खप्रत्ययः विधेयः। आदौ स्वतन्त्रः कुलीनशब्दः निर्मेयः। कुलशब्दात् खप्रत्यये सति कुलीन इति शब्दं साधयतु। ततः परम् आढ्य इति शब्देन सह कुलीन इति शब्दस्य समासं करोतु। कुलीनशब्देन आढ्यशब्दस्य, नाम आढ्यशब्दः पूर्वपदम् उत्तरपदं कुलीनशब्दः, एवं कर्मधारयं करोतु। आढ्यश्चैषः कुलीनश्च इति प्रयोगः तदापि लप्स्यते एव खलु। अतः अपूर्वपदादन्यतरस्याम् इत्यत्र अपूर्वपदग्रहणं न कर्तव्यं, प्रकारान्तरेण अपि आढ्यकुलीन इति शब्दः सिद्धः भवति इति। एवं खलु? तदेव कथयति कुलीनशब्देन कर्मधारयेतु तत् अप्रतीतिरिति भेदः। नाम कुले आढ्यत्वस्य अप्रतीतिः भविष्यति, स्फुटतया प्रतीतिः न भविष्यति। कुले आढ्यत्वस्य प्रतीतेरूपं यत् फलम् अस्ति, नाम एतादृशः अर्थः यः अपेक्षितः वर्तते, सः अर्थः आढ्यशब्दस्य कुलशब्देन सह आदौ कर्मधारयसमासं विधाय ततः परं खप्रत्यये कृते एव सा प्रतीतिः अथवा तादृशः अर्थः लप्स्यते इति। अतः तदन्ताद् एव अत्र आढ्यकुलशब्दात् एव अत्र ख इति प्रत्ययः वक्तव्यः। उत्तरसूत्रे अपूर्वपदात् इति ग्रहणसामर्थ्यात्। तच्च कथं तत्र ज्ञापकं भवति इति अस्माभिः विवरणं कृतमेव। समीचीनं। ततः अग्रे एतावानेव विशेषः तत्र कुलात्खः इति सूत्रे भवति। इदानीम् अस्माभिः अग्रिमं सूत्रम् अत्र पठ्यते। अग्रिमं सूत्रं भवति अपूर्वपदादन्यतरस्यां यड्ढकयम् इति। एवं खलु? साक्षात् अग्रिमं सूत्रम् अष्टाध्याय्याम् इदमेव। अत्रापि यदि भवतां पुस्तके सूत्रसङ्ख्या या वर्तते तत्र पादः चतुर्थः यदि निर्दिष्टः वर्तते तर्हि तत् सम्यक् कृत्वा तत्र प्रथमं पादं कुर्वन्तु। चतुर्थाध्यायस्य प्रथमपादस्य 40 सूत्रम् इदं भवति। समीचीनं भवतु। पदच्छेदः अपूर्वपदात् इति प्रथमं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। अन्यतरस्याम् इति तत्र सप्तमे विभक्तिप्रतिरूपकम् अव्ययं भवति। विभक्तिप्रतिरूपकाणि अव्ययानि च अस्माभिः अव्ययप्रकरणे पठितानि, तेषां परिचयः प्राप्तः। यड्ढकयौ इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति। तत्र समासः द्रष्टव्यः, नाम विग्रहः द्रष्टव्यः। अपूर्वपदात् यद्यपि गतसूत्रे उक्तमेव तथापि तत्र औपचारिकतया अत्रापि उच्यते। अविद्यमानं पूर्वपदं यस्य तत् अपूर्वपदं तस्मात् अपूर्वपदात् इति। अग्रे
यड्ढकयम् इत्यत्र यत् च ढकञ्च यड्ढकयम् इति अत्र इतरेतरयोगद्वन्द्वसमासः अवगन्तव्यः। अपूर्वपदात् इत्यत्र बहुव्रीहिः च अस्ति। सम्यक्। कुलात् खः इत्यतः कुलात् इत्यनुवर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतत् सर्वम् अत्र लभ्यते। ततः किं कथयति व्याख्यातः पश्यन्तु। कुलादित्येव इति कथयति। नाम कुलशब्दाद् एव एषा व्यवस्था का यत् अपि च ढकयं मूले उक्तं खलु। अग्रे कथयति पूर्वपदरहितात्। पूर्वपदं यदा कुलशब्दस्य न भवति, केवलः कुलशब्दः एव यदा अस्माभिः विवक्षितः भवति, तादृशात् पूर्वपदरहितात् कुलात् नाम कुलशब्दात् अपत्ये नाम अपत्यार्थे यड्ढकयं वास्तः विकल्पेन यत् प्रत्ययः ढकञ् प्रत्ययः च भवति इति अर्थः, इति सूत्रस्य अर्थः भवति। अग्रे किं कथयति पक्षे ख इति मूले उक्तं खलु। पक्षे खः इति नाम अपरस्मिन् पक्षे ख इति प्रत्ययः अपि भवति इति। समीचीनम्। कथयति यड्ढकयोः अभावपक्षे इत्यर्थः। नाम यस्मिन् पक्षे यत् प्रत्ययः न भवति, ढक् प्रत्ययः न भवति, तस्मिन् पक्षे ख इति प्रत्ययः अपि अत्र भवति। तत्र क्रमशः रूपाणि तत्र क्रमशः उदाहरति। आदौ यत् पक्षे उदाहरिष्यति, तदनन्तरं ढकञ् पक्षे, तदनन्तरं ख प्रत्ययपक्षे उदाहरिष्यते। यत् पक्षे अस्ति बहुकूल्या इति। तत्र कथयति नैव कुल्यः इति उदाहरति। व्याख्याता साक्षात् प्रत्युदाहरणस्य आरम्भं कुर्वन्नस्ति। ततः पूर्वम् अस्माभिः उदाहरणानि साधनीयानि वर्तन्ते। कुलस्य अपत्यं पुमान् इति विग्रहे कुलशब्दात् यत् प्रत्ययः भवति कुल्यः इति रूपं सिद्धं भवति। ढकयः पक्षे अपि कुलस्य अपत्यं पुमान् इत्येव विग्रहः अलौकिकविग्रहः, तथा कुलशब्दात् ढकञ् इति प्रत्ययः। ढकयः ढक इति अवशिष्यते। कुल ढक आदिवृद्धिः यतः ढकञ् अस्ति इत्यतः। कौल ढक ढकारस्य एय इति आदेशः। कौल एय क ढकारोत्तरवर्ति अकारस्तु तथैव तिष्ठति। कौल एय अक अक इत्यत्र अ इति ढकारोत्तरवर्ति अकारः इत्यर्थः। ततः कौले भत्वात् अकारलोपः भविष्यति खलु। कौल इत्यत्र लकारोत्तरवर्ति यः अकारः तस्य लोपः भविष्यति। अतः कौल एयक मेलनेन कौलेयक इति रूपं सिद्ध्यति। ततः सुप्रत्ययः सस्य रुत्वविसर्गे सति कौलेयकः इति लभ्यते। सम्यक्। ततः अग्रे पक्षे ख प्रत्ययः भवति। यथा अन्यतरस्यां विकल्पेन इत्युक्तं खलु। ख प्रत्ययपक्षे कुलशब्दात् पूर्वत् ख स्थाने ख प्रत्ययः ख स्थाने ईनादेशः आयने ईनीयः इत्यनेन कुलीनः इति रूपं सिद्ध्यति। इदानीं प्रत्युदाहरणं तत्र पृच्छति किं
पदग्रहणं किम् अपूर्वपदादन्यतरस्याम् इति खलु उच्यते। तत्र पदग्रहणं कुतः? कथयति बहुकुल्यः बाहुकुलेयकः बहुकुलीनः इति। नाम तत्र बहुकुल्यः इत्यत्र पूर्वपदत्वं नास्ति, अथवा यत्र पूर्वपदत्वम् अस्ति तत्र यड्ढकयों न भवतः, एवं खलु। यथा वस्तुतः पदग्रहणम् इत्यस्य इमानि अपि प्रत्युदाहरणानि भवितुम् अर्हन्ति, अथवा पदग्रहणस्य चारितार्थ्यम् एभिः उदाहरणैः अपि स्पष्टीभविष्यति। कैः? बहुकुल्यं, बाहुकुलेयः, बहुकुलीनः। परन्तु अपूर्वपदात् इति समग्रस्य पदस्य यदि प्रत्युदाहरणम् अवगन्तव्यं तर्हि आढ्यकुलीनः इत्येव प्रत्युदाहरणमस्ति। आढ्यकुलशब्दात् यड्ढकयों न भवतः। कुतः? यतः पूर्वपदत्वं तस्य वर्तते, एवं खलु। ख प्रत्ययः तु भवितुमर्हति, तत् कथं भवितुमर्हति तदस्माभिः गतसूत्रे पठितम्, एवं खलु। तर्हि भवन्तः अत्र पदग्रहणं किम् इति पृष्ट्वा कथं बहुकुल्यः, बहुकुलेयकः, बहुकुलीनः इत्यादीनि उदाहरणानि उक्तानि। येषु त्रिषु अपि उदाहरणेषु बहु इति पूर्वपदत्वेन दृश्यते खलु। अतः अत्र पूर्वपदत्वम् अस्ति एव खलु। अतः कथं यड्ढकयों? अपि च ख प्रत्ययः तत्र सञ्जातः, एवं किल। तर्हि तत्र उच्यते, व्याख्यातारं पश्यन्तु, विभाषासुपः इति बहुच प्रत्ययः न पदम् इति। अग्रे अस्माभिः एकं सूत्रं पठिष्यते। प्रत्ययः परश्च इत्यस्य अपवादः सः। विभाषासुपः बहुच पुरस्तात्तु इति। तत्र सुबन्तं यत् पदं वर्तते तस्य बहुच इति प्रत्ययः भवति, परन्तु सः प्रत्ययः परतः न भवति। बहुच इति बहु इति शब्दः अपि वर्तते, अङ्गीकुर्मः। तस्य त्रिषु अपि लिङ्गेषु पदानि सम्भवन्ति, अङ्गीकुर्मः। बहुः इति पुल्लिङ्गे, बह्वी इति स्त्रीलिङ्गे, बहु इति नपुंसकलिङ्गे। उकारान्तस्य गुरुवत् रूपाणि, ईकारान्तस्य नदीवत् रूपाणि, उकारान्तस्य च नपुंसकलिङ्गे मधुशब्दवत् रूपाणि। समीचीनं। परन्तु अत्र यः बहु दृश्यते, बहु इति शब्दः दृश्यते, तत् बहु इति शब्दरूपेण अथवा पदरूपेण नास्ति। अयं कश्चन प्रत्ययः वर्तते, तत्र च काचित् विशिष्टा व्यवस्था भवति। सः प्रत्ययः परतः न भवति, सः प्रत्ययः पूर्वमेव भवति। अर्थात् यत् प्रातिपदिकं भवति, यत् पदं भवति, तस्मात् पूर्वं तस्य प्रत्ययस्य विधानं भवति। तत् सूत्रश्रवणेनापि ज्ञायते। विभाषा बहुच पुरस्तात्तु, नाम अपि च विकल्पेन। विस्तरेण तु तत्सूत्रं यत्र आगमिष्यति तत्र विषयः स्फुटतां यास्यति। समीचीनं। कथयति, अतः पूर्वपदरहितत्वात् यड्ढकञ्खाः, यत् च ढकञ्च खश्च, यड्ढकञ्खाः इति अत्र इतरेतरयोगद्वन्द्वः आश्रितः वर्तते। यड्ढकञ्काः भवन्त्येव इत्यर्थः। तेन तत्र
बहु नाम कुलशब्दात् प्रत्ययः कः बहुच प्रत्ययः बहुकुल इत्यस्मात् यत् प्रत्ययः भवत्येव बहुकुल्यः इति। ततः बाहुकुलेयः बहुकुलशब्दात् ढक् प्रत्ययपक्षे आदिवृद्ध्यादिकं कृत्वा ए आदेशं च कृत्वा बाहुकुलेयः इति रूपं सिद्ध्यति। ततश्च ख प्रत्ययपक्षे बहुकुलीनः इत्यपि प्रयोगः सिद्ध्यति। अयं बहु इति प्रत्ययः कस्मिन् अर्थे भवति इति अग्रे ज्ञास्यते। तत्र ईषद् असमाप्तौ कल्पप्देशे देशीयरः इत्यतः प्रायः ईषद् असमाप्तौ अथवा ईषदर्थे किमपि भवति इति विस्तरेण अग्रे द्रक्ष्यामः। भवतु। इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते एवं महाकुलादैङ्खयम् इति। तस्य पदच्छेदः द्रष्टव्यः। महाकुलात् पञ्चमी विभक्तेः एकवचनम् अस्ति। ऐङ्खयम् इति प्रथमा विभक्तेः एकवचनम् अस्ति। ऐञ्च खञ्च ऐङ्खयम् इति इतरेतरयोगद्वन्द्वः वर्तते। किं कथयति व्याख्याता? अनुवर्तते इति मूले पश्यन्तु। अन्यतरस्याम् इत्यनुवर्तते नाम गतसूत्रात् अन्यतरस्याम् अर्थात् विकल्पविधानम् अत्र अनुवर्तते। अन्यत् किं किं? तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र अनुवृत्त्या लभ्यते। समीचीनम्। ततः अग्रे किं कथयति? व्याख्याता तत्र अन्यथा नाम अन्यतरस्याम् इति अनुवर्तते। यदि तस्य अनुवर्तनमत्र न स्यात् तर्हि किं स्यात् तद् कथयति। अन्यथा महाविभाषाधिकारे महाविभाषा तद्धितेषु का इति चेत् समर्थानां प्रथमाद्वा इति स्यात् इति पूर्वमपि अस्माभिः तत्र कश्चन विचारः कृतः आसीत्। महाविभाषाधिकारे अपवादेन मुक्ते उत्सर्गस्य अप्रवृत्तेः पीलायाः वा इत्यत्र उक्तपूर्वसूत्रोक्तः खो न स्यादिति भावः। पीलाया वा इत्यत्र उक्तत्वात् अयं विषयः तत्र विस्तरेण महोदयेन व्याख्यात्र तत्रैव उक्तः आसीत्। तं विषयमत्र पुनः स्थापयन् अस्ति। नाम यदि अन्यतरस्यामिति अनुवर्तनमत्र न स्वीक्रियेत नाम विकल्पः महाविभाषाद्वारा एव सिद्धः खलु। अतः अपवादेन मुक्ते पुनः उत्सर्गः न प्रवर्तते इति काचित् इति या परिभाषा वर्तते उत्सर्गस्य अप्रवृत्तेः नाम तर्हि उत्सर्गस्य प्रवृत्तिः न स्यात्। उत्सर्गस्य प्रवृत्तिः यदि न स्यात् तर्हि पूर्वसूत्रोक्तः खो न स्यात् इति भावः। तर्हि पूर्वसूत्रेण यः ख प्रत्ययः उक्तः वर्तते केन? ख इत्यनेन यः उत्सर्गः वर्तते तस्य प्रवृत्तिः अत्र न स्यात्। तस्य सर्वथा बाध एव स्यात्। नाम अपवादेन मुक्ते उत्सर्गस्य प्रवृत्तिः न भवति इति परिभाषायाः अत्र उपस्थितिः स्यात्। सा परिभाषा अत्र यथा उपस्थिता न स्यात् तदर्थं गतसूत्रात् अन्यतरस्याम् इति पदस्य ग्रहणं कर्तव्यम्। अयञ्च विषयः पीलाया वा इति सूत्रपठनवेलायां तस्याः परिभाषायाः स्थापनपूर्वकं तस्याः प्रयोजनपूर्वकं च पूर्वम् अयं विषयः व्याख्यातः वर्तते। विस्तरार्थं पुनः भवन्तः पीलाया वा इति सूत्रं प्रति गत्वा पुनः द्रष्टुं शक्नुवन्ति। समीचीनम्।
तदाह पक्षे ख इति। तत्र उक्तवान् खलु मूले पक्षे खः, तथा सति आदिवृद्धिर्नेति भावः, नाम यस्मिन् पक्षे ख प्रत्ययः भवति तस्मिन् पक्षे आदिवृद्धिर्न भविष्यति इति। तर्हि महाकुलशब्दात् क्रमशः तत्र ऐं प्रत्ययः भविष्यति, खञ् अपि भविष्यति, ख इत्यपि भविष्यति। खञ् खय खञ् ख खयोः अयं भेदः, एकत्र अनुबन्धः वर्तते, अपरत्र अनुबन्धः नास्ति। अतः एकत्र अनुबन्धाश्रितं कार्यं भविष्यति आदिवृद्धिरूपम्, अपरत्र तु तन्न भविष्यति। अतः महाकुलस्य अपत्यं महाकुलः ऐ प्रत्ययपक्षे अस्ति। इदं रूपं महाकुलः, सम्यक्। महाकुल ऐ आदिवृद्धि, महाकुल भत्वात् अलोपः, महाकुल महाकुल सु सस्यऋत्विसर्गे सति महाकुलः इति। ततः महाकुलीनः। तत्र महाकुलशब्दात् अनेनैव सूत्रेण खञ् प्रत्ययपक्षे सति आदिवृद्धिः भवति। ख स्थाने ईनादेशः आयनीयीनीयः इत्यनेन महाकुलीनः इति सिद्ध्यति। ख प्रत्ययपक्षे तु महाकुलीनः तावदेव इत्यस्मात् महाकुल ख ईनादेशः महाकुलीन इत्येव सिद्ध्यति, नान्यत्। समीचीनम्। ततः अग्रिमं सूत्रं तत्र भवति दुष्कुला। एतावान् एव विशेषः गतसूत्रे वर्तते, अतः वयम् इदानीम् अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रिमं सूत्रम् इत्थम् अस्ति, दुष्कुलाढक् इति। सूत्रे द्वे पदे स्तः, दुष्कुलात् इति एकं, ढक् इति अपरम्। एवं खलु। तत्र अन्यतरस्यां मूले किं कथयति, पूर्ववदिति सूत्रस्य अर्थकरणसमये पूर्ववत्पक्षे खः इति। नाम अन्यतरस्याम् इति ग्रहणानुवृत्तेरिति भावः, नाम अन्यतरस्याम् इति अत्रापि अनुवर्तते एव इत्यर्थः। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति तु सर्वं लभ्यते एव। समीचीनं। तर्हि कानि रूपाणि साधनीयानि मूले पश्यन्तु। दौष्कुलेयः दुष्कुलीनः इति। दुष्टं चैतत्कुलं च दुष्कुलम्। एवमेव गतसूत्रे अपि महाकुलम् इति किल, तस्य विग्रहः महच्चैतत्कुलं च महत्कुलम्। एवं तत्र विग्रहः ज्ञातव्यः। समीचीनम्। अस्तु, तर्हि दुष्कुल इति शब्दात् तत्र एतेन सूत्रेण केन, दुष्कुलाढक्, ढक् प्रत्ययपक्षे रूपं भविष्यति दौष्कुलेयः, आदिवृद्धौ ए आदेशे अलोपे च। दौष्कुलेय सुप्रत्ययः सस्य ऋत्विसर्गे सति दौष्कुलेयः इति सिद्ध्यति। ततः पक्षे ख प्रत्ययः यत्र भवति तत्र तु दुष्कुलीनः इति रूपं भवति। समीचीनम्। इति एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति स्वसुश्छः इति। पदच्छेदं द्रक्ष्यामः।
स्वसुः इति पञ्चमी विभक्तेः एकवचनम् अस्ति। छः इति प्रथमा विभक्तेः एकवचनम् अस्ति। तस्यापत्यम् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि लभ्यते। व्याख्याता कथयति अपत्ये इति शेषः। नाम स्वसृ इति प्रातिपदिकं भवति खलु ऋकारान्तः, तस्मात् प्रातिपदिकात् अपत्ये अर्थे छ इति प्रत्ययः भवति। एवं खलु। अतः तत्र रूपं भवति स्वश्रीयः। कथयति व्याख्याता छस्य ई आदेशः। नाम स्वसृ इति शब्दात् छ प्रत्ययः, छकारस्य ईय इति आदेशः। स्वसृ ईय स्वसृ ईय। अग्रे व्याख्याता कथयति ऋकारस्य अण्। नाम स्वसृ इत्यत्र विद्यमानः यः ऋवर्णः तस्य स्थाने यण् अणन यण् भवति। नाम रेफः आगच्छति इको यणचि इत्यनेन। अतः स्वस् ऋ ईय स्वश्रीय। सुप्रत्ययः सस्य ऋत्वविसर्गे सति स्वश्रीयः इति रूपं तत्र सिद्ध्यति। एतावान् विशेषः अत्र सूत्रे वर्तते। अग्रिमं सूत्रं पश्यामः। भ्रातुर्व्यच्च इत्यस्ति अग्रिमं सूत्रम्। तत्र सूत्रस्य पदच्छेदः इत्थं भवति। भ्रातुः पञ्चमी विभक्तेः एकवचनं भवति। तत्र व्यत् इति प्रथमा विभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। तत्र गतसूत्रात् स्वसुश्छः इत्यस्मात् छः इति अनुवर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति च तत्र अन्येपि अधिकाराः लभ्यन्ते। मूले कथयति सूत्रार्थकरणे चाच्छः। नाम चकाराच्छः प्रत्ययोऽपि भवति। तर्हि कः अर्थः? अर्थः एवं भ्रातृ इति ऋकारान्तात् शब्दात् अपत्ये अर्थे व्यत् इति प्रत्ययः भवति। चकाराच्छश्च अर्थात् व्यत् प्रत्ययोऽपि भवति। व्यत् इति कश्चन प्रत्ययः तकारस्य इति संज्ञा भवति, तस्य व्य इत्येव अवशिष्यते। अग्रे किमुच्यते? चकाराच्छ प्रत्ययोऽपि अत्र भवति इति व्याख्यात्रा नोक्तम्। अस्माभिः सूत्रार्थः अवगन्तव्यः। अग्रे कथयति तत्र उदाहरणम् इदानीं निर्मातव्यं। व्याख्याता किं कथयति तद् द्रष्टव्यं। तकारः तित्स्वरितम् इति स्वरार्थ इति बोध्यम् इति। नाम तत्र भ्रातुर्व्यच्च इत्यत्र व्यत् इति यः प्रत्ययः विहितः तत्र तकारस्य ग्रहणं नास्ति। सः इति संज्ञकः। कुतः? तित्स्वरितम् इत्यनेन स्वरितस्वरः अपेक्षितः निर्मिते रूपे। अतः तत्प्रयोजनं तित्करणस्य वर्तते इति। समीचीनं। तर्हि उदाहरणं साधनीयं। भ्रातृव्यः इति भ्रातृयः इति च। भ्रातृशब्दात् व्यत् प्रत्ययः भवति, तस्य व्य इति अवशिष्यते। भ्रातृव्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति भ्रातृव्यः इति रूपं सिद्ध्यति। एवं खलु। पक्षे छ प्रत्ययः यत्र भवति तत्र भ्रातृ छ स्थाने इ आदेशः भ्रातृ इय ऋवर्णस्य यणवर्णः रेफः भवति। भ्रातृ इय भ्रातृय
इति रूपं सिद्ध्यति। एवं खलु? अतः तत्र भ्रातुः अपत्यं भ्रातृव्यः अपि भवितुम् अर्हति, भ्रातृयः इत्यपि भवितुम् अर्हति। समीचीनम् इति एतावान् एव विशेषः अस्मिन् सूत्रे वर्तते। अग्रे सूत्रं वर्तते व्यंसपत्ने इति। तत्र मूले उक्तं भ्रातुर्व्यंस्यात् अपत्ये इति तु सूत्रार्थः। अदु पदच्छेदं पश्यामः। सूत्रस्य प्रथमं पदं भवति व्यन् इति, द्वितीयं पदं भवति सपत्ने। व्यन् इति प्रथमान्तं वर्तते, प्रथमाविभक्तेः एकवचनान्तं। सपत्ने, सपत्ने इति सपत्न इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तं भवति। भ्रातुर्व्यच्च इत्यस्मात् सूत्रात् भ्रातुः इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतच्च सर्वम् अत्र लभ्यते। समीचीनम्। अर्थं कथयति भ्रातुर्व्यंस्यादपत्ये। नाम प्रत्ययेन अपत्यम् उच्यते। नाम अपत्यार्थे अयं प्रत्ययः भवति। कः? व्यन्। एषः नित् प्रत्ययः वर्तते व्यन्, यतः नकारस्य इत् संज्ञा अत्र भवति, अतः। सम्यक्। अग्रे किं कथयति? मूले पश्यन्तु। प्रकृतिप्रत्ययसमुदायेन शत्रौ वाच्ये। सपत्नशब्दः शत्रुवाचकः अपि अस्ति खलु? अतः किं कथयति? प्रकृतिप्रत्ययसमुदायेन, नाम भ्रातृ इति प्रकृतिः, व्यन् इति प्रत्ययः, ताभ्यां यः समुदायः, नाम पदं, प्रकृतिप्रत्यययोः समुदायः पदमेव खलु? अतः तेन समुदायेन शत्रौ वाच्ये, नाम सपत्नार्थः गम्यमानः स्यात्, शत्रुर्थः गम्यमानः स्यात्। तदा एव भ्रातृशब्दात् व्यन् इति नित् प्रत्ययः भवति इति कथयति व्याख्याता। भ्रातृशब्दार्थस्तु न विवक्षितः। तत्र मम प्रकाशने अथवा मम हस्ते या प्रतिः अस्ति तत्र भ्रतृ इति जातम् अस्ति। नाम भ्रा इत्यत्र आकारः न श्रूयते, अतः तत्र आकारं योजयन्तु, शुद्धं कुर्वन्तु तं पाठं। यदि भवतां सविधे अपि सा अशुद्धिः अस्ति तर्हि। समीचीनं। किं कथयति? भ्रातृशब्दार्थस्तु न विवक्षितः। प्रकृते भ्रातृशब्दस्य अर्थः अत्र न विवक्षितः अस्ति। कुतः? कथयति अग्रे। यद्यपि मूले उक्तमेव, मूले उक्तं विषयम् अत्र प्रमाणीकरोति व्याख्याता। तथा च तत्र भ्रातृशब्दोत्तरत्वे व्यन् प्रत्ययार्थः शत्रुः इति। नाम भ्रातृशब्दात् परतः यदा व्यन् इति प्रत्ययः विधीयते तर्हि तस्य अर्थः शत्रुः इति भवति इति भाष्ये स्पष्टं। भाष्ये अयं तत्र विचारः स्पष्टः वर्तते। तर्हि उदाहरणं किं साधनीयम् इति चेत् भ्रातृव्यः शत्रुः, नाम शत्रुः इति उदाहरणं न साधनीयं, परन्तु भ्रातृव्यः इत्येव उदाहरणं साधनीयं। परन्तु प्रकृतिप्रत्ययसमुदायेन अत्र शत्रुः उक्तः भविष्यति।
भ्रातुः अपत्यं पुमान् इत्येव अत्र विग्रहः कर्तव्यः, परन्तु तादृशः एषः भ्रातृव्यः यः अस्माकं शत्रुः भवति, एवं किल। यथा अत्र ऐतिह्यम् उदाहरणं स्वीकर्तुं शक्यते। यद्यपि लोके अद्यत्वे तथा जायन्ते, स्वीयाः तत्र भ्रातृव्याः शत्रवः सम्पद्यन्ते, भूमिविवादमादाय वा पारिवारिकं विवादमादाय वा अथवा अनिष्टायाः स्वार्थस्य पूर्त्यर्थं वा। ऐतिह्ये भवन्तः महाभारते द्रष्टुं शक्नुवन्ति। तत्र पाण्डोः दुर्योधनादयः भ्रातृव्याः आसन्। तर्हि कथं ज्ञातव्यं? यतः एतद् भिन्नार्थे अपि अस्माभिः पूर्वं भ्रातृव्यः इति रूपं साधितमेव खलु। इति चेत् स्वरभेदेन ज्ञातव्यम्, एवं खलु। भ्रातृव्यः इत्यत्र स्वरितस्वरः उच्चार्यते यदि, तर्हि न, एषः भ्रातुः अपत्यम्, एषः शत्रुः न। भ्रातृव्यः इति शब्दे उच्चारिते नित् स्वरः उच्चार्यते यदि, नित् स्वरः कः? तत्स्वरप्रकरणे स्फुटीभविष्यति। तर्हि उच्चारणेनैव ज्ञायते, ओह् एषः शत्रुः इति, अयं मम भ्रातृव्यः ममैव शत्रुः इति। नाम मम भ्रातुष्पुत्रः मम शत्रुः इत्यर्थः। समीचीनम् इति विशेषः अस्ति उदाहरणे। अन्या प्रक्रिया तु सर्वा भ्रातृव्य इति पूर्वं यथा साधिता तद्वदेव, यतः अनुबन्धभेदः अर्थभेदश्च तावदेव। तत्र भाष्यस्य प्रामाण्यमपि प्रदत्तमेव। इदानीम् अग्रे कश्चन विचारः अत्र उपस्थाप्यते, सः श्रूयताम्। व्याख्याता तस्य विचारस्य अवतरणिकाम् उपस्थापयन् अस्ति। कथयति, ननु पाप्मना भ्रातृव्येण इति कथं, कश्चन प्रयोगः वर्तते। पाप्मना भ्रातृव्येण, पाप्मा इत्यत्र पाप्मन् इति मूलशब्दः भवति। पाप्मा, पाप्मानौ, पाप्मानः, एवं रीत्या रूपाणि भवन्ति। तत्र तृतीयाविभक्तेः एकवचने पाप्मना इति रूपं भवति। समीचीनं। प्रयोगः केनचन कविना कृतः अथवा क्वचित् लक्षितः प्रयोगः, लक्ष्यते प्रयोगः। पाप्मना भ्रातृव्येण इति कथं, नाम अयं प्रयोगः कथं, कापत्तिः? कथयति, पाप्मनः अपत्यत्वाभावात् खलु। नाम पाप्मा इत्यस्य च रूपम्, इत्यस्य अर्थः कः? पापम् इत्येव अर्थः भवति। पापं भ्रातृव्यः इति यदा पापम् इति विशेषणं दद्मः तर्हि तत्र पाप्मनः अपत्यं, पाप्मनः तु अपत्यं भवितुं नार्हत्येव, एवं खलु। विशेषणं प्रदत्तं वर्तते कस्य कृते? भ्रातृव्य इत्यस्य कृते। किं? पाप्मना इति। तद्विशेषणं कथं युज्यते? यतः पाप्मा यद्वर्तते, अर्थात् पापं यद्वर्तते, तस्य अपत्यं कथं वा भवितुम् अर्हति, एवं खलु। भ्रातुः अपत्यं भवितुम् अर्हति, पाप्मनः अपत्यं भवितुं नार्हति, यस्य च अर्थः पापम् इति अस्ति। इति काचित् आपत्तिः अत्र
प्रकटिता वर्तते। नाम तर्हि भ्रातृशब्देन शब्दात् व्यन् इति प्रत्ययः अपि न स्यात् इति। एवं खलु? यतः पापम् एव अत्र भ्राता वर्तते इति अस्ति वस्तुतः विवक्षा। पापमेव भ्रातृत्वेन अत्र विवक्षितं वर्तते। तर्हि पापमेव यदि भ्राता, तर्हि पाप्मा, पाप्मा अर्थात् पापं, पाप्मा एव यदि भ्राता, तर्हि पाप्मनः अपत्यं कथं भवितुमर्हति इति अत्र शङ्क्यते। तर्हि तथा चेत् तर्हि भ्रातृशब्देन व्यन् प्रत्ययः अपि कथं, पाप्ना भ्रातृव्येण इति प्रयोगः कथं स्यात् इति आशङ्क्यते। तदेव उक्तवान्, पाप्मनः अपत्यत्व अभावादित्यत आह किमाह पाप्मना भ्रातृव्येण इति रूपचारात्। मूले पश्यन्तु, पाप्मना भ्रातृव्येण इति यः प्रयोगः सः तु उपचारात्। कः उपचारः अर्थात् लक्षणा। का लक्षणा? हिंसकत्वगुणयोगात् लाक्षणिकः इत्यर्थः इति। नाम तत्र पाप्मा इत्यस्य अर्थः नाम तस्मिन् भ्रातुः अपत्ये तत्र हिंसकादिगुणाः विवक्षिताः भवन्ति अत्र। नाम अत्र पापम् एव भ्राता इति न, परन्तु भ्राता यः वर्तते तस्मिन् हिंसकत्वादिकं वर्तते, अतः कृत्वा नाम तस्मिन् हिंसकत्वादिकं सर्वम् अत्र, यतः हिंसकः पापी भवति खलु, हिंसकत्वादिकम् अत्र लक्षणया आरोप्यते। पाप्मा इति विशेषणदानेन लक्षणया तत्र तस्य हिंसकत्वादिकं पाप्मन् इति शब्देन बोध्यम्। अतः अत्र पापं भ्राता नास्ति, परन्तु भ्राता यः वर्तते तस्मिन् हिंसकत्वादिगुणाः अत्र लक्षणया पाप्मन् इति शब्दप्रयोगद्वारा अवगन्तव्याः। तेन अत्रापि व्यन् प्रत्ययः सम्भवति, पाप्मा भ्रातृव्येण इति प्रयोगः सिद्धः भवति इति अस्मिन् प्रयोगे तत्र व्यन् प्रत्ययस्य अनापत्तिम् अप्राप्तिं प्रकटय्य तस्य लक्षणया अत्र समाधानाय प्रयत्नः कृतः वर्तते। तत्र तत्त्वबोधनिकारः किं कथयति पश्यन्तु। यत्तु वृत्तिकृता उक्तम् अपत्यार्थः अत्र नास्ति एव इति तदुपेक्ष्यम्, उपक्ष्यम् इति जातमस्ति, उपेक्ष्यम् इति कर्तव्यं मम टीकायाम्। अस्तु, तद् उपेक्ष्यं भाष्यविरोधात् इति मनसि निधाय आह। वृत्तौ तत्र अपत्यार्थः नास्ति एव इत्युक्तं। किमाह पाप्मनेति श्रुतिगतभ्रातृव्यशब्दस्य गतिं वदति किम्? श्रुतौ अयं प्रयोगः क्वचित् कृतः अस्ति इति भाति। कः प्रयोगः? पाप्मना भ्रातृव्येण। श्रुतौ कृतश्चेत् तर्हि वैदिकाः जानीयुः। अस्तु, वैदिकाः इतोपि अधिकम् अस्मिन् विषये जानीयुः इति यदि तत्त्वबोधिनीकारेण श्रुतिशब्देन वेद एव विवक्षितः तर्हि। उपचारादिति कथयति, अत्रिपङ्कं पुमान् पाप्मा पापं किल्बिषकल्मकम् इत्यमरः इति। नाम अत्र पाप्मा इत्यस्य अर्थान् कथयन् अस्ति, अमरकोशस्य उदाहरणं प्रदाय। कः? तत्त्वबोधिनीकारः कथयति, न हि पापं भ्रातुरपत्यं भवति इत्यतः भाक्ते एव अयं प्रयोगः इति भावः इति। आपत्तिः वस्तुतः एषा, एतेन विषयः इतोपि स्फुटीकृतः। पापं यद् वर्तते तद् भ्रातुः अपत्यं न भवितुम् अर्हति खलु। वस्तुतः इदमेव समाधानं। पूर्वं यद् बालमनोरमायाः पङ्क्तिः या मया व्याख्यातुं यः यत्नः कृतः तत् न सङ्गच्छते। एतत् समाधानं स्वीकुर्वन्तु।
नाम किमर्थं तत्र व्यन् प्रत्ययः न सम्भवति तत्त्वबोधिन्यां सरलतया इतोपि स्पष्टतया उक्तम् अस्ति। पश्यन्तु, न हि पापं भ्रातुरपत्यं भवति, नाम पापं यद् भवति तद् भ्रातुः अपत्यं भवितुं नार्हति इत्यतः भाक्ते एव अयं प्रयोगः इत्यतः आह। अतः नाम पृथक्तया एव अयं प्रयोगः भवति। पाप्मना भ्रातृव्यः, तेन पाप्ना भ्रातृव्येण, एवं रीत्या प्रयोगः अत्र लक्षणया अवगन्तव्यः इति अर्थः। नाम पापम् इत्यस्य अयम् अर्थः, सः तस्य अपत्यं, भ्रातुः अपत्यं हिंसकः वर्तते इति एतादृशम् अर्थं पुरस्कृत्य लक्षणया तस्य प्रयोगः तत्र व्यन् प्रत्ययः साधनीयः। तत्तु सर्वैः ज्ञायते, पापं कदापि अपत्यं भवितुं नार्हति, वा न वा? अपत्यत्वेन तु कश्चन अवयवी अपेक्षितः तत्र, तथापि लक्षणया तत्र पाप्मा इत्यनेन पदेन सः हिंसकादिः वर्तते इति लक्षणया तत्र प्रयोगसिद्धिः क्रियते इति विशेषः। इदानीं तत्त्वबोधिनीं पठित्वा इदानीं बालमनोरमापङ्क्तिः इतोपि स्फुटा भवति इति भाति। ननु किमुक्तं बालमनोरमायां? ननु पाप्मा भ्रातृव्येण इति कथं? पाप्मनः अपत्यत्वाभावात्। इदानीं स्पष्टता जाता तत्रापि। नाम पापं यद्भवति, आदौ पाप्मा इत्यस्य अर्थः सम्यक्तया बुद्धौ स्थापनीयः। नाम पापं यद्भवति तद् अपत्यत्वेन कदापि भवितुं नार्हति। यतः पापं किमपि वस्तुविशेषः न भवति, सः तु कश्चन गुणविशेषः वर्तते, काचित् वृत्तिः वर्तते, मनसः वृत्तिः वर्तते, एवं खलु? अतः अपत्यत्व अभावात् तत्र अयं प्रयोगः, नाम भ्रातृशब्देन तस्मिन् अर्थे व्यन् प्रत्ययः न स्यात्। तदा तत्र उच्यते उपचारात्, नाम लक्षणया। नाम पाप्मा सः, नाम तत् पापरूपः एव अस्ति, तथा तस्मिन् हिंसादयः दुर्गुणाः वर्तन्ते, अतः सः पापरूपः वर्तते इत्यर्थः। समीचीनम् इति विशेषः तत्र व्यञ्जपत्ने इति सूत्रे वर्तते। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं पठामः। अस्य सूत्रस्य तु एतावानेव विशेषः आसीत्। तत्र अग्रिमं सूत्रं भवति रेवत्यादिभ्यष्ठक् इति पदच्छेदः द्रष्टव्यः। रेवत्यादिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं रूपं भवति। ठक् इति प्रथमान्तं भवति। विग्रहः कथं? रेवती आदिः येषां ते रेवत्यादयः, तेभ्यः रेवत्यादिभ्यः। कः प्रत्ययः? ठक् इति भवति, भवतु नाम। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वम् अत्र अनुवर्तते। कसूत्रार्थः? रेवत्यादिगणपठितेभ्यः शब्देभ्यः अपत्ये अर्थे ठक् इति प्रत्ययः भवति। सम्यक् इति सूत्रार्थः। उदाहरणानां सिद्धेः पूर्वम् अथवा अग्रिमसूत्रस्य आरम्भात् पूर्वं रेवत्यादिगणे के के शब्दाः पठिताः वर्तन्ते तेषाम् एकवारं पाठः कर्तव्यः। तत्र च शब्दाः एवं भवन्ति: रेवती, अश्वपाली, मणिपाली, द्वारपाली, वृकवञ्चिन्, वृकबन्धु, वृकग्राह, कर्णग्राह, दण्डग्राह, कुक्कुटाक्ष, कुकुदाक्ष, चामरग्राह इति रेवत्यादिः इति रेवत्यादिगणः। समीचीनम्। अग्रे व्याख्याता किं किं कथयति तद्वयं द्रक्ष्यामः। सूत्रार्थः कृतः एव, परन्तु व्याख्यापूर्वकम् अग्रे सरणम् अग्रिमपाठे करिष्यामः।
अद्य तावत् अस्य पाठस्य अत्रैव उपसंहरणं क्रियते, अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अपत्याधिकारप्रकरणस्य अयं 34 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।